Vismaya Vishto Nishtaroma Nishtaroma Dhananjayaha Pranamya Shirasadevam Dhritanjalir Abhashata Tatasya Vismayavishto Nishtaroma Dhananjayaha Pranamya Shirasadevam Dhananjaya filled with wonder, his star standing on the end, then bowed his head to the goddess, spoke with joint palms. Arjuna Vacha, Pashyami Devam. Stava Deva Dehi. Sarvam Stata. Bhuta Vishesha Sanghane. Brahmanamisham. Kamalasanastam. Rishimsta Sarvan. Puragamsta Divyan. Arjuna Vacha. Pashyami Devam Stava Deva Dehe. Sarvam Stata. Arjuna says, O God, I see all the gods in your body, and many types of beings from the Lord of creation, seated on the lotus, all the sages and celestial serpents. Aneka Bahudara, Vakranetram, Pashyamitvam, Sarvatonantarupam, Nantam Namadhyam, Napunastavadim. Pashyami Vishveshvara. Vishvarupa. Anika Bahudara Vakranetram. Pashyami Tvam Sarvatonantarupam. Nantam Namadhyam Napunastavadim. Pashyami Vishveshvara Vishvarupa. I see your infinite form from every side, with many arms, stomachs, mouths and eyes. Neither the end nor the middle, nor the beginning do I see. O Lord of the universe, cosmic form. Kiridinam. Gadinam chakrinancha. Tejo rashim. Sarvato dipta mantam. Pashyami Tvam
पश्यामि त्वां दुर्निरीक्षं समन्तात् दुर्निरीक्षं समन्तात् दुर्निरीक्षं समन्तात् दीप्तानलार्का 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 द्युतिमप्रमेयम् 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 किरीटिलम् गदिलम् छत्रिलम् च तेजो राशिम् सर्वतो दीप्तमन्तम् पश्यामि त्वाम् दुर्निरीक्षम् समन्ता दीप्तानलार्कद्युतिमप्रमेयम् To look at blazing all around like the burning fire and the sun in the infinite brilliance. Vamaksharam, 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 Paramam Veditavyam, Paramam Veditavyam, Paramam Veditavyam, Vamasya Vishvasya, Vamasya Vishvasya. मस्य विश्वस्य परं निधानम् परं निधानम् परं निधानम् ममव्यय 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 शेषत धर्मगोप्ता शाश्वत धर्मगोप्ता शाश्वत धर्मगोप्ता सनातनस्त्वम् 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 पुरुषो मतो मे पुरुषो मतो मे पुरुषो मतो मे त्वमक्षरम् परमम् वेदितव्यम् त्वमस्य विश्वस्य परम् निधानम् त्वमव्ययः शाश्वत धर्मगोप्ता सनातनस्त्वम् पुरुषो मतो मे अनादिमध्यान्तम् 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 अनन्तवीर्यम् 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 अनन्तबाहुम् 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 शशिसूर्यनेत्रम् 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 पश्यामि त्वाम् पश्यामि त्वाम् पश्यामि त्वाम् दीप्तहुताशवक्त्रम् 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 स्वतेजसा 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 विश्वमिदम् तपन्तम् विश्वमिदम् तपन्तम् विश्वमिदम् तपन्तम् अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुम् शशिसूर्यनेत्रम् पश्यामि त्वाम् दीपहुताशवक्त्रम् स्वतेजसा विश्वमिदम् तपन्तम् I see you without a beginning, middle or end, infinite in power and many arms, the sun and the moon being your eyes, the blazing fire, your mouth, the whole universe caught by your radiance. Yava Prithivyor, Yava Prithivyor, Yava Prithivyor, इदमन्तरं हि इदमन्तरं हि इदमन्तरं हि व्याप्तं त्वयैकेन व्याप्तं त्वयैकेन व्याप्तं त्वयैकेन दिशश्च सर्वाः दिशश्च सर्वाः दिशश्च सर्वाः दृष्ट्वाद्भुतम् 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 रूपमुग्रं तवेदम् रूपमुग्रं तवेदम् रूपमुग्रं तवेदम् लोकत्रयम्
लोकत्रयम् लोकत्रयम् प्रव्यथितं महात्मन् प्रव्यथितं महात्मन् प्रव्यथितं महात्मन् यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदम् लोकत्रयं प्रव्यथितं महात्मन् The space between the earth and the heaven and everything is filled by you alone, O great being. Having seen your wonderful and terrible form, the three worlds tremble with fear. Amihitvam, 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 Surasandha Vishanti. केचित् भीता केचित् भीता केचित् भीता प्राञ्जलयो गृह्णन्ति प्राञ्जलयो गृह्णन्ति प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा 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 महर्षिसिद्धसङ्घाः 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 स्तुवन्ति त्वाम् स्तुतिभिः पुष्कलाभिः अमाहि त्वां सुरसङ्घा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः विश्वेश्विनौ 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 मरुतश्चोष्मपाश्च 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 गन्धर्वयक्षासुर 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 सिद्धसङ्घा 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 वीक्षन्ते त्वाम् वीक्षन्ते त्वाम् वीक्षन्ते त्वाम् विस्मिताश्चैव सर्वे विस्मिताश्चैव सर्वे विस्मिताश्चैव सर्वे रुद्रादित्या वसवो ये च साध्या विश्वोऽश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रुद्रादादित्यागो सञ्जा विश्वदेव अश्विन्मारुदाहुष्मवान्द्रेतोसगन्धर्वा यक्षा असुरा एन् सिद्धादरा लुकिङ्ग् At you in amazement. Rupam Mahatte, Rupam Mahatte, Rupam Mahatte, Bahuvatra Netram, Bahuvatra Netram, Bahuvatra Netram, Mahabaho, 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 Bahubahu Rupadam, Bahubahu Rupadam. बहुबाहुरुपादम् बहूदरम् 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 बहुदं श्राकरालम् बहुदं श्राकरालम् बहुदं श्राकरालम् दृष्ट्वा लोका दृष्ट्वा लोका दृष्ट्वा लोका प्रव्यथितास्तथाहम् प्रव्यथितास्तथाहम् प्रव्यथितास्तथाहम्
रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुर्वादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तदाहम् With many mouths and eyes and with many arms, thighs and feet with many stomachs and belching dust. O mighty Arun, the world are terrified and so am I. Nabhasprisham, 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 Deeptamanekavarnam. दीप्तमनेकवर्णम् व्याप्ताननम् दीप्तविशालनेत्रम् दीप्तविशालनेत्रम् दृष्ट्वा हि त्वाम् प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो नभस्पृशं दीप्तमनेकवर्णम् व्याप्ताननं दीपविशालनेत्रम् दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि चते मुखानि नलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव काला नलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास धृतराष्ट्रस्य पुत्राः सर्वे सहैवाव निपालसङ्गैः भीष्मो द्रोण सूतपुत्रस्तथा सौ सहास्मदीयैरपि योधमुख्यैः
अमी चत्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवा नीलपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि योद्धुमुख्यैः पालसं सहृतराष्ट्रा विद्मनि